मनोबुद्ध्यहङ्कारचित्तानि नाहं न ना च श्रोत्रजिह्वे न च ग्राणनेत्रे न च तेजो न वायु चिदानन्दरूप शिवोऽहं शिवोऽहं न च प्राणसंज्ञो न वै पञ्चवायुर्नवासप्तधातुर्नवापञ्चकोशः न वाक्पाणिपादं न चोपस्तपायुः चिदानन्दरूप शिवोऽहं शिवोऽहं न मे द्वेषरागौ न मे नकामो मदो नैव मात्सर्यभावः न धर्मो न चार्थो न कामो न मोक्ष चिदानन्दरूप शिवोऽहं शिवोऽहं न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञः अहं भोजनं नैव भोज्यं न भोक्त चिदानन्दरूप शिवोऽहं शिवोऽहं न मृत्युर्नशङ्का न मे जातिभेदः पिता नैव मेनैव वाता न जन्म न बन्धुर्न मित्रं गुरुर्नैव शिष्य चिदानन्दरूप शिवोऽहं शिवोऽहम् अहं निर्विकल्पो निराकाररूपो विभुत्वा च सर्वत्र सर्वेन्द्रियाणां न वासङ्गतं नैव मुक्तिर्न मेय चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहं चिदानन्दरूप शिवोऽहं शिवोऽहम्